ी गुरुभ्यो नमः श्रीगुरु अष्टकम् शरीरं सुरूपं तथा वा कळत्रं यसचारुचित्रं धनं मेरुतुल्यं मनक्षेन्नग्नं गुरो रङ्घ्रिपद्वि ततखिं ततक्िं ततक्ं तत किम् कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्दिजातं मनच्छे न लग्नं गुरोरङ्ग्रिपद्मे तत किं तत् किं तत् किं तत किम् षडङ्गादिवेदो मुखे सास्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनक्षे न लग्नं गुरोरङ्ग्रिपद्मे तत किं तत किं तत किं तत किम् विदेशेषु मान्यः स्वदेशेषु धन्यः मत्तो न जान्यः मनक्षे न लग्नं गुरोरङ्घ्रिपद्मे तत् किं तत् किं तत् किं तत किम् क्षमामण्डले भूपभूपालवृन्दै सदा सेवितं यस्य पादारविन्दं मनच्छे न लग्नं गुरोरङ्ग्रिपद्मे तत किं तत् किं तत किं तत किम् यशो मे गतं दिक्षुदा न जगद्वस्तु सर्वं यत्प्रसादात् मनच्छे न लग्नं गुरोरङ्ग्रिपद्मे ततखिं ततख्यं तत् किं तत किं न भोगे न योगे न वाजिराजौ न वित् तेषु चित्तं मनक्षे न लग्नं गुरोरङ्घ्रिपद्मे तत किं तत किं तत् किं तत किम् अरण्ये न वा स्वस्य गेहे न कार्ये न देहे मनोवर्तते मे त्वनर्घ्ये मनक्षे न लग्नं गुरोरङ्घ्रिपद्मे तथक् किं तथक् किं तथक् किं तथक् किं गुरोरष्टकं यः पठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी गेहि लभेद्वाञ्छितार्धं पदं ब्रह्मसङ्गनं गुरोरुक्तवाक्ये मनो यस्य लग्नम्